सूर्यारिष्टे तु सम्प्राप्ते सूर्यपूजाञ्च कारयेत्। सूर्यध्यानं प्रवक्ष्यामि आत्मपीडोपशान्तये। ॐ आकृष्टेनेत्यस्य मन्त्रस्य हिरण्यस्तूपर्षिः सविता देवता त्रिष्टुप्छन्दः अधिदेवता प्रत्यधिदेवता सहिता सूर्यग्रहप्रसादसिद्ध्यर्थे सूर्यग्रह आराधने विनियोगः। ॐ वेदीमध्ये ललितकमले कर्तिकायां रथस्थः सप्ताश्वोर्कोरुणरुचिवपुः सप्तरज्जुद्विबाहुः गोत्रे रम्ये बहुविधगुणे काश्यपाख्ये प्रसूतः कालिङ्गाख्ये विषयजनितः प्राङ्मुखः पद्महस्तः पद्मासनः पद्मकरोद्विबाहुः पद्मद्युतिः सप्ततुरङ्गवाहः दिवाकरो लोकवपुः किरीटी मयि प्रसादं विदधातु देवः। ॐ आकृष्णेन रजसा वृत्तमानो निवेशयन् अमृतं मर्त्यं च हिरण्ययेन सभिता रथेन देवो याति भुवनानि पश्यन् अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् कद्धृत्राय प्रचेतसे मेढुष्टमाय तुभ्यसे वोचेमशन्तमगुं हृदे। अधिदेवता प्रत्यधिदेवता सहिता सूर्यग्रहे आगच्छ। सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्याम्बरधरं रक्तच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणं प्राङ्मुखं पद्मासनस्थं द्विभुजं सप्ताश्वं सप्तरज्जुं कलिङ्गदेशाधिपतिं काश्यपसगोत्रं प्रभवसंवत्सर माघकृष्णसप्तम्यां भानुवासरे विशाखानक्षत्रे जातं सिंहराश्यधिपतिं किरीटिनं सुखासेनं पत्नीपुत्र परिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य मध्ये वृत्तुलाकारमण्डले ॐ स्थापिता ताम्रप्रतिमारूपेण गोधूमधान्यस्योपरि सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्जितमस्तु। चन्द्रारिष्टे तु सम्प्राप्ते चन्द्रपूजाञ्च कारयेत्। चन्द्रध्यानं प्रवक्ष्यामि मनःपीडोपशान्तये। ॐ आप्यायस्वेत्यस्य मन्त्रस्य गौतमर्षिः सोमो देवता गायत्री छन्दः अधिदेवता प्रत्यधिदेवता सहिता चन्द्रग्रहप्रसादसिद्ध्यर्थे चन्द्रग्रह आराधने विनियोगः। ॐ आग्नेयभागे सरथो दशाश्वश्चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरश्रपीठे गदाधराङ्गो हिमवत्स्वभावः श्वेताम्बरश्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः किरीटी श्रेयांसि विदधातु देवः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णयं भवावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापस्य विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषे सहस्राक्षरा परमे व्योमन्। अधिदेवता प्रत्यधिदेवता सहिता चन्द्रग्रहे आगच्छ। चन्द्रग्रहं। श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरधरं श्वेतच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणे कुर्वाणं दशाश्वरथवाहनं प्रत्यङ्मुखं द्विभुजं दण्डधरं यामुनदेशाधिपतिम् आत्रेयसगोत्रं नन्दनसंवत्सर कार्तीकशुक्लपूर्णिमास्याम् इन्दुवासरे कृत्तिकानक्षत्रे जातं किरीटिनं सुखासीनं पत्नीपुत्र परिवारसमेतं कर्काटकराश्यधिपतिं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य आग्नेयदिग्भागे समचतुरश्राकारमण्डले स्फटिकप्रतिमारूपेण श्वेततण्डुलधान्यस्योपरि चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्चितं। कुजारिष्टे तु सम्प्राप्ते कुजपूजाञ्च कारयेत्। कुजध्यानं प्रवक्ष्यामि रोगपीडोपशान्तये। ॐ अग्निर्मूर्धेत्यस्य मन्त्रस्य विरूपर्षिः अङ्गारकग्रहो देवता गायत्री छन्दः अधिदेवता प्रत्यधिदेवता सहिता अङ्गारकग्रहप्रसादसिद्ध्यर्थे अङ्गारकग्रह आराधने विनियोगः। ॐ यां एकदा शक्तिधरश्च शूलीवरप्रदो याम्य मुखोऽतिरिक्तः कुजस्त्ववन्ती विषयस्त्रिकोटस्तस्मिन् भरद्वाज कुले प्रसूतः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृतो धरासुतशक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। ॐ अग्निर्मूर्धादिवक्प्रकृत्पतिः पृथिव्या अयम् अपागुं रेतागुं सजिन्वति स्योना पृथिवी भवान् वृक्षरा निवेशनी यच्छानः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुं हितेने वजयामसि गामश्वं पोषयित्नवासनो मृडातीदृशे। अधिदेवता प्रत्यधिदेवता सहिता अङ्गारकग्रहे हागच्छ अङ्गारकग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्याम्बरधरं रक्तच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणे कुर्वाणं मेषवाहनं दक्षिणाभिमुखं चतुर्भुजं गदाशूलशक्तिधरम् अवन्तिदेशाधिपतिं भारद्वाजसगोत्रम् अक्षयसंवत्सर श्रावणशुक्लत्रयोदश्यां भौमवासरे पूर्वाषाढानक्षत्रे जातं मेषवृश्चिकराश्यधिपतिं किरीटिनं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य दक्षिणदिग्भागे त्रिकोणाकारमण्डले स्थापित रक्तचन्दनप्रतिमारूपेण आढकधान्यस्योपरि अङ्गारकग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्चितम्। ॐ बुधारिष्टे तु सम्प्राप्ते बुधपूजाञ्च कारयेत्। बुधध्यानं प्रवक्ष्यामि बुद्धिपीडोपशान्तये। ॐ बुद्बुद्ध्यस्वेत्यस्य मन्त्रस्य नारायणऋषिः बुधग्रहो देवता त्रिष्टुप्छन्दः अधिदेवता प्रत्यधिदेवता सहित बुधग्रहप्रसादसिद्ध्यर्थे बुधग्रह आराधने विनियोगः। ॐ उदङ्मुखो मागधचो हरिस्तश्चात्रेयगोत्रः शरमण्डलस्थः स खड्गचर्मोरुगदाधरोऽग्नस्त्वीशानभागे वरदः सुपीतः। पीताम्बरः पीतवपुः किरीटी चतुर्भुजो दण्डधरश्च सौम्यः चर्मासदृक् सोमसुतः सुमेरुसिंहाधिरूढो वरदो बुधश्च। ॐ बुद्बुध्यस्माग्ने प्रतिजागृकेन मिष्टापूर्ते सगुन्द्रजेथामयं च पुनः कृण्वग्स्त्वा पितरञ्जुवानमन्वातागुन्ते त्वयि तन्तुमेतम् इदं विष्णुर्विचक्रमे त्रिधा निदधे पदं समूढमस्य भागं सुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वदा वृत्वात्यतिष्ठद्दशाङ्कुलम् अधिदेवता प्रत्यधिदेवता सहित बुधग्रहे आगच्छ। बुधग्रहं पीतवर्णं पीतगन्धं पीतपुष्पं पीतमाल्याम्बरधरं पीतच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणं सिंहवाहनम् उदङ्मुखं चतुर्भुजं खड्गचर्माम्बरधरं मगधदेशाधिपतिम् आत्रेयसगोत्रं सौम्यसंवत्सर ज्येष्ठकृष्ण एकादश्यां सौम्यवासरे भरणीनक्षत्रे जातं कन्यामिथुनराश्यधिपतिं किरीटिनं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य ईशान्यदिग्भागे बाणाकारमण्डले स्थापित स्वर्णप्रतिमारूपेण मुद्गधान्यस्योपरि बुधग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्चितम्। ॐ गुर्वरिष्टे तु सम्प्राप्ते गुरुपूजाञ्च कारयेत् गुरुध्यानं प्रवक्ष्यामि पुत्रपीडोपशान्तये। ॐ बृहस्पते अतियदर्गेत्यस्य मन्त्रस्य गृत्सनमतर्षिः बृहस्पतिग्रहो देवता जगति छन्दः अधिदेवता प्रत्यधिदेवता सहित बृहस्पतिग्रहप्रसादसिद्ध्यर्थे बृहस्पतिग्रह आराधने विनियोगः। ॐ सौम्ये सुदीर्घे चतुरश्रपीठे रथेऽङ्गिराः पूर्वमुखस्वभावः दण्डाक्षमाला जलपात्रधारी सिन्ध्वाक्षदेशे वरदः सुरेशः कनकाम्बरः कनकवपुः किरीटी चतुर्भुजो देवगुरुः प्रशान्तः तथासि दण्डं च कमण्डलं च तथाक्षसूत्राद्वरदोऽस्तु मह्यम्। बृहस्पते अतियदृग्यो अर्हात्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवसर्तप्रजा ततस्मासु द्रविणन्धेः चित्रं ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषे मतस्रुच वेन आवह स बुद्धिनिया उपमा अस्य विष्ठाः सतश्चयो निमसतश्च विवह इन्द्रं वा विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। अधिदेवता प्रत्यधिदेवता सहित बृहस्पतिग्रहे आगच्छ। बृहस्पतिग्रहं कनकवर्णं कनकगन्धं कनकपुष्पं कनकमाल्याम्बरधरं कनकच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणे कुर्वाणं कनकाश्ववाहनं बुदङ्मुखं पद्मासनस्थं चतुर्भुजं दण्डाक्षमालाजलपात्रधारिणं सिन्धुदेशाधिपतिम् आङ्गीरसगोत्रम् आङ्गीरसनामसंवत्सरवैशाखशुक्ल एकादश्यां गुरुवासरे उत्तरफल्गुणी नक्षत्रे जातं धनुर्मीनराश्यधिपतिं किरीटिनं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य उत्तरदिग्भागे दीर्घचतुरश्राकारमण्डले स्थापित स्वर्णप्रतिमारूपेण क्षणकधान्यस्योपरि बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्चितम्। ॐ शुक्रारिष्टे तु सम्प्राप्ते शुक्रपूजाञ्च कारयेत्। शुक्रध्यानं प्रवक्ष्यामि पत्नी पीडोपशान्तये। ॐ शुक्रन्ते अन्यदित्यस्य मन्त्रस्य भरद्वाजर्षिः शुक्रग्रहो देवता त्रिष्टुप्छन्दः अधिदेवता प्रत्यधिदेवता सहित शुक्रग्रहप्रसादसिद्ध्यर्थे शुक्रग्रह आराधने विनियोगः। ॐ प्राच्यां भृगुर्भोजकटिप्रदेशः स भार्गवः पूर्वमुखस्वभावः स पञ्चकोणेषु रथाधिरूढो दण्डाक्षमालाव्रतोऽम्बुपात्रः। श्वेताम्बरश्वेतवपुः किरीटी चतुर्भुजो दैत्यगुरुः प्रशान्तः तथा चिदण्डं च कमण्डलं च तथा क्षसूत्राद्वरदोऽस्तु मह्यम्। ॐ शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनेद्यव्रिवासे विश्वाहि माया अवसस्पधावो भद्राते पूषन्यहरातिरस्तो इन्द्राणी मासु नारिषु सुपत्नीमहमश्रवं नह्यस्या अपरञ्चन जरसामरते पतिः। इन्द्रमरुत्वयः पाहि स्वामिं यथा शार्याते अपि वः तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः। ॐ अधिदेवता प्रत्यधिदेवता सहित शुक्रग्रहे आगच्छ। शुक्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरधरं श्वेतच्छत्रध्वजरथ पताकादिशोभितं तुत्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाणं श्वेताश्ववाहनं प्राङ्मुखं पद्मासनस्थं चतुर्भुजं दण्डाक्षमालाजटावल्कलधारिणं काम्भोजदेशाधिपतिं भार्गवसगोत्रं मन्मथनामसंवत्सर चैत्रशुक्ल एकादश्यां भृगुवासरे मघानक्षत्रे जातं तुला वृषभराश्यधिपतिं किरीटिनं सुखासेनं पत्नी पुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य प्राग्भागे पञ्चकोणाकारमण्डले स्थापित रजतप्रतिमारूपेण राजमाषधान्यस्योपरि शुक्रग्रहमवाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वार्चितम्। ॐ शन्यरिष्टे तु सम्प्राप्ते शनिपूजाञ्च कारयेत्। शनिध्यानं प्रवक्ष्यामि प्राणपीडोपशान्तये। ॐ शमग्निरग्निभिरित्यस्य मन्त्रस्य इळिम्बिलर्षिः शनैश्चरग्रहो देवता पुष्टिच्छन्दः अधिदेवता प्रत्यधिदेवता सहिता शनैश्चरग्रहप्रसादसिद्ध्यर्थे शनैश्चरग्रह आराधने विनियोगः। ॐ चापासनो गृध्ररथः सुनीलः प्रत्यङ्मुखः काश्यपजः प्रतीच्यां शशूलचापेषु वरप्रदश्च सौराष्ट्रदेशे प्रभवश्च शौरिः। नीलद्युतिर्नीलवपुः किरीटी गृध्रस्थितिश्चापकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रशान्तः स चास्तु मह्यं वरमन्दगामी। ॐ शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः शंवातो वात्वरपा अपसृधः यमाय सोमगुं सुनुत यमाय जुहुता हविः यमकं ह यज्ञो गच्छत्यग्निदूतो अलङ्कृतः प्रजापतेन त्वदेतान्यञ्जो विश्वा जातानि पतिता बभूव। यत्कामास्ते जुहोमस्तन्नो अस्तु वैग्स्यामपतयोरयीणाम्। अधिदेवता प्रत्यधिदेवता सहिता शनैश्चरग्रहे आगच्छ। शनैश्चरग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्याम्बरधरं नीलच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुं प्रदक्षिणीकुर्वाण गृध्ररथं चापासनस्थं प्रत्यङ्मुखं चतुर्भुजं शूलायुधधरं सौराष्ट्रदेशाधिपतिं काश्यपसगोत्रं विभवसंवत्सर माघकृष्णचतुर्दश्यां मन्दवासरे श्रविष्ठानक्षत्रे जातं मकरकुम्भराश्यधिपतिं किरीटिनं सुखासीनं पत्नीपुत्र परिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य पश्चिमदिग्भागे धनुराकारमण्डले स्थापिता अयः प्रतिमारूपेण तिलधान्यस्योपरि शनैश्चरग्रहदेवताम् आवाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्वर्चितम्। ॐ राह्वरिष्टे तु सम्प्राप्ते राहुपूजाञ्च कारयेत्। राहुध्यानं प्रवक्ष्यामि चक्षुः पीडोपशान्तये। ॐ कयानश्चित्रेत्यस्य मन्त्रस्य वामदेव ऋषिः राहुग्रहो देवता गायत्री छन्दः अधिदेवता प्रत्यधिदेवता सहिता राहुग्रहप्रसादसिद्ध्यर्थे राहुग्रह आराधने विनियोगः। ॐ पैठीनसो बर्बरदेशजातशूर्पासनसिंहगतस्वभावः यां याननो नैऋतिदिक्कराळो वरप्रदशूलसचर्मखड्गः नीलाम्बरो नीलवपुः किरीटी कराळवक्त्रः करवालशूली चतुर्भुजश्चर्मधरश्च राहुः सिंहाधिरूढो वरदोऽस्तु मह्यम्। ॐ कयानश्चित्र आभुवदूति सदावृधः सखा कयाशिचिष्ठया वृता आयङ्गौः पृश्निरक्रमेतसनन्मातरं पुनः पितरं च प्रयन्त्सुवः। नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। अधिदेवता प्रत्यधिदेवता सहिता राहुग्रहे आगच्छ। राहुग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्याम्बरधरं नीलच्छत्रध्वजरथ पताकादिशोभितं सूर्यग्रहस्य नैऋतिदिग्भागे शूर्पाकारमण्डले स्थापित सीसप्रतिमारूपेण माषधान्यस्योपरि राहुग्रहमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरम् इदमर्घ्यमिदं पाद्यमिदमाचमनीयं सकलाराधनैः स्वर्चितम्। ॐ केत्वरिष्टे तु सम्प्राप्ते केतुपूजाञ्च कारयेत्। केतुध्यानं प्रवक्ष्यामि ज्ञानपीडोपशान्तये। ॐ केतुं कृण्वन्नित्यस्य मन्त्रस्य मधुश्छन्दर्षिः केतुगणो देवता गायत्री छन्दः अधिदेवता प्रत्यधिदेवता सहिता केतुगणप्रसादसिद्ध्यर्थे केतुगण आराधने विनियोगः। ॐ ध्वजासनो जैमिनिगोत्रजोऽन्तर्वेदेषु देशेषु विचित्रवर्णः यां याननो वायुदिशि प्रखड्गः चर्मासिभिश्चाश्च सुतश्च केतुः धूम्रोद्विबाहुर्वरदो गदाभर्गृध्रासनस्थो विकृताननश्च किरीटिकेयूरविभूषिताङ्गः स चास्तु मे केतुगणप्रशान्तः। ॐ केतुं कृण्वन्न केतवेपेशो मर्या अपेशसे। समुषद्भिरजायधाः। सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्र चित्रतमं वयोधां चन्द्रं रयिं पुरवीरं बृहन्तं चन्द्र चन्द्राभिर्गृणते युवस्व। ब्रह्मा देवानां पदवीः कवीनामृषर्विप्राणां महेशो मृगाणां श्येनो गृध्राणाकुस्पधितिर्वनानागुं सोमः पवित्रमत्येतिरेभण्डो अधिदेवता प्रत्यधिदेवता सहिता केतुगणेह गच्छ केतुगणं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्याम्बरधरं चित्रच्छत्रध्वजरथ पताकादिशोभितं दिव्यरथसमारूढं मेरुम् अप्रदक्षिणीकुर्वाणं किरीटिनं सुखासीनं पत्नीपुत्र परिवारसमेतम्। ॐ दिव्यरथसमारूढं ध्वजासनस्थं दक्षिणाभिमुखं द्विबाहुं गदाधरम् अन्तर्वेदिदेशाधिपतिं जैमिनीगोत्रं कीलकसंवत्सर मार्गशिर अमावास्यां भौमवासरे मूलानक्षत्रे जातं मीनलग्नप्रयुक्तं सिंहासनासीनं ग्रहमण्डले प्रविष्टमस्मिन्नधिकरणे सूर्यग्रहस्य वायव्यदिग्भागे ध्वजाकारमण्डले स्थापिता कांस्यप्रतिमारूपेण कुलुत्थधान्यस्योपरि केतुगणमावाहयामि स्थापयामि पूजयामि। स्थापनानन्तरमिदमर्घ्यमिदं पाद्यम् इदमाचमनीयं सकलाराधनैः स्पर्चितम्। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। सर्वेषाम् आस्तिकभक्तमहाजनानां सहकुटुम्बानां सपरिवाराणाम् आदित्यादिनवग्रहदेवता परिपूर्ण अनुग्रहप्रसादसिद्धिरस्तु। समस्त ग्रहपीडापरिहारो अस्तु। तथास्तु।